ओम सहस्रशीर्षं देवं विश्वाक्षं विश्वशंभुं विश्वं नारायणं देवमक्षरं परमं पदं विश्वतत्परमानित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुष सत्कृष्णमुपजीवति पदिं विश्वस्यात्मेशरं शाश्वतं शिवमच्युतं नारायणं महात्मेयं विश्वात्मानं परायणं नारायण परो ज्योतिरात्मा नारायण परः नारायण परं ब्रह्मा दत्तं नारायण परः नारायण परो ध्याता ध्यानं नारायण परः यच्च किञ्चित् तत्सर्वं दृश्यते श्रूयते पिबा अन्तर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविं समुद्रे एतं विश्वशम्भुवम् पद्मकोश प्रतीराजकं हृदयं चाप्यतो मुखम् अधो निष्ठ्याभ्यामुपरि तिष्ठति ज्वालमाला कुलं भारी विश्वस्यायतनं महद सन्दरकं शिराभिस्कृन्दं भक्त्या भोजसन्निभम् तस्यान्ते सुशिरकं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वार्चित् विश्वतो मुखा सोग्रभुग्विभजन् तिष्ठानाहारमजरः कवि दीर्यबुद्धमदशायी रश्मयस्तस्य सन्तता सन्तापयति सन्देहामापादत नमस्तका तस्य मध्ये वैनिशिका अन्योढ्यो व्यवस्थितः लीलतो यदमध्यस्था विद्युल्लेखेव भास्वरा नीवारशूकवत्तन्वी पीता भास्यत्वमुपमा तस्य शिलाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिव स हरिसेन्द्र सोऽक्षर परमस्वराट् यो मां पुष्पं वेदा पुष्पमान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पमान् प्रजावान् पशुमान् भवति य एवं वेदा यो मामायतनं वेदा आयतनवान् भवति अग्निर्वापामायतनम् आयतनवान् भवति यो अग्निरायतनं वेदा आयतनवान् भवति आपो वै अग्निराजतनम् आयतनवान् भवति य एवं वेदा लोपामायतनं वेदा आयतनवान् भवति वायुर्वा अपामायतनम् आयतनवान् भवति यो वायुरायतनं वेदा आयतनवान् भवति आपो वै वायुरायतनम् आयतनवान् भवति य एवं वेदा लोपामायतनं वेदा आयतनवान् भवति असो वै तपन्नपामायतनम् आयतनवान् भवति यो भुष्य तपद आयतनं वेदा आयतनवान् भवति आपो वै आमुष्य तपद आयतनम् आयतनवान् भवति य एवं वेदा लोपामायतनं वेदा आयतनवान् भवति चन्द्रमा वा अपामायतनम् आयतनवान् भवति यश्चन्द्रमस आयतनं वेदा आयतनवान् भवति आपो वै चन्द्रमस आयतनम् आयतनवान् भवति य एवं वेदा लोपामायतनं वेदा आयतनवान् भवति नक्षत्राणि वा अपामायतनम् आयतनवान् भवति यो नक्षत्राणामायतनं वेदा आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति य एवं वेदा लोपामायतनं वेदा आयतनवान् भवति पर्जन्यो वा अपामायतनम् आयतनवान् भवति यः पर्जन्यस आयतनं वेदा आयतनवान् भवति आपो वै पर्जन्यस आयतनम् आयतनवान् भवति य एवं वेदा लोपामायतनं वेदा आयतनवान् भवति संवत्सरो वा अपामायतनम् आयतनवान् भवति यः संवत्सरस आयतनं वेदा आयतनवान् भवति आपो वै संवत्सरस आयतनम् आयतनवान् भवति य एवं वेदा योपामायतनं वेदा आयतनवान् भवति योक्ष्मां परिश्रितां वेदा प्रत्येव कृष्णति
ओम राजाधिराजाय प्रसन्नसाहिने नमो वयं वैश्वनाय गुरुमहे समे कामां कामकामाय वयं कामेश्वरो वैश्वणो ददातु कुबेराय वैश्वणाय महाराजाय नमः ओम स्वस्ति साम्राज्यं भोज्यं साराज्यं वैराज्यं पारमे महाराज्यमाधिपत्यमयं समन्तपर्यासार्वभौमसार्वायुषः आं धाता पुरा स्वात् पृथिवी समुद्रपर्यन्ताय एकराणि ओं तत्ब्रह्म ओं तद्वायु ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पूर्व नमः अंतश्चरिभूतेजुगुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वशत्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मस्त्वं प्रजापति त्वं तदापो आपोच्योतिरसोमृतं ब्रह्म भूर्भुवः स्वः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्म शिवो मे अस्तु सदाशिवोम् गणपतिबप्पा मङ्गलमूर्ति।